अथ सप्तदशसर्गः कृताभिषेको रामस्तु सीता सौमित्रिरेव च तस्मात् गोदावरी तीरात् ततो जग्मुक्स्वमाश्रमम् आश्रमं तमुपागम्य राघवस्तकलक्ष्मणकां कृत्वा पौर्वाक्निकं कर्म पर्णशालामुपागमतु उवास सुखितस्तत्र पूज्यमानो महर्षिभिः लक्ष्मणी न सख प्रात्रा चकार विविध कथाका स रामः पर्णशालायामासीनः सख सीतया विरराज महाबाहुश्चित्रया चन्द्रमायिमा तथासीनस्य रामस्य कथा संसक्तचेतसखा तं देशं राक्षसी काचिदा च कामयद्रुश्चया सा तु शूर्पणखा नाम तसग्रीवस्य रक्षसखा भगिनी राममासात्य ददर्श त्रिदशोपमम् सिंहोरस्कं महाबाहुं पद्मपत्रनिभीक्षणम् आजानुबाहुं दीप्तास्यमतीव प्रियदर्शनम् गजविक्रान्तगमनं जटामण्डलधारिणं सुकुमारं महासत्त्वं पार्थिवव्यञ्जनान्वितं राममिन्दीवरश्यामं कन्दर्पसदृशप्रभम् बभूवेन्द्रोपमं दृष्ट्वा राक्षसी काममोहिता सुमुखं दुर्मुखी रामं वृत्तमध्यं महोदरी विशालाक्षं विरूपाक्षी सुकेशं ताम्रमूर्धजा प्रीतिरूपं विरूपासा सुस्वरं भैरवस्वरा तरुणं दारुणा वृद्धा दक्षिणं वामभाषिणी न्यायवृत्तं सुदुर्वृत्ता प्रियमप्रियदर्शना शरीरजसमाविष्टा राक्षसी वाक्यमब्रवीतु जटीतापसरूपेण स भार्यस्य रचापद्रुतु आगतस्त्वमिमं देशं कथं राक्षससेवितम् किमागमनकृत्यन्ते तत्त्वमाख्यातुमर्हसि एवमुक्तस्तु रामस्य शूर्पणखज्ञापरं तपः ऋजुबुद्धितया सर्वमाख्यातुमुपचक्रमे अनृतं न हि रामस्य कदाचिदपि सम्मतं विशेषेणाश्रमप्तस्य समीपे श्रीजनस्य च आसीत् दशरथो नाम राजा त्रिदशविक्रमः तस्याहमग्रजपुत्रो रामो नाम जनैः श्रुतः भ्रातायं लक्ष्मणो नाम यवीयान् मामनुव्रतः इयं भार्या च वैदेही मम सीतेति विस्तृता नियोगात्तु नरेन्द्रस्तस्य पितुर्मातुश्च व्यन्त्रितः धर्मार्थं धर्मकाङ्क्षी च वनं वस्तुमिकागतः त्वां तु वेदितुमिच्छामि कथकथ्यतां क्वासि कस्य वा न हि तावन्मनोज्ञाङ्गी राक्षसी प्रतिभासि मा इह वां किं निमित्तं त्वमागता ब्रूहि तत्मतका सप्रभित्वचनं श्रुत्वा राक्षसी मदनार्तिता श्रूयतं राम वक्ष्यामि तत्त्वार्थं वचनं मम अहं शूर्पणखा नाम राक्षसी कामरूपिणी अरण्यं विचरामीदमेका सर्वभयङ्करा रावणो नाम मे भ्राता बनीयान् राक्षसीश्वरः वीरो विस्रवसत्पुत्रो यदि ते स्तोत्रमागतः प्रवृत्तनिद्रश्च सदा कुम्भकर्णो महाबलः विभीषणस्तु धर्मात्मा न तु राक्षसचेष्टितः प्रख्यातवीर्यौ तचरणे भ्रातरौ करदूषणौ तानकं समतिक्रान्ता रामत्वा पूर्वदर्शनात्
समुपेतास्मि भावेन भर्तारं पुरुषोत्तमम् अहं प्रभावसम्पन्ना स्वच्छन्दफलगामिनी चिराय भवमेव त्वा सीताया किं करिष्यसि विकृता च विरूपा च न चेयं सदृशी तव अहमेवानुरूपा ते भार्यारूपेण पश्य माम् इमां विरूपामसतीं कराळां निर्नतोदरीम् अनेन ते सह भ्रात्रा भक्षयिष्यामि मानुषीं ततः पर्वतशृङ्गाणि वनानि विविधानि च पश्यन् सह मया कान्तदण्डकान् विचरिष्यसि इत्येवमुक्तः काकुत्सः प्रहस्यमधिरेक्षणाम् इदं वचनमारेभि वक्तुं वाक्यविशारदका इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे सप्तदश सर्गः